अथ श्रीपुरुषसूक्तम्। हरिः ॐ। सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्पृत्वा त्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम्। उतामृतत्वशीशानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः। पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुषः। पादोऽस्येह भवत्पुनः ततो विख्वं व्यक्रामः शनानशने अभि ततो विराडजायत विराजो अधिपुरुषः। स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः। तस्माद्यज्ञात् सर्वहूताः संभृतं प्रखदाज्यम्। पशोस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहूतरिचः। सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दशवा अजायन्त ये के चोभयादतः। गावो ह जग्निरे तस्मात्तस्माज्जाता अजावयः। तं जज्ञं बर्हि किं प्रोक्षन् पुरुषं जातमग्रतः। तेन देवा अयजन्त साध्या ऋखयश्च ये यत्पुरुषं यदधुः कतिधा व्यकल्पयन्। मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः। ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत। श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत। पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन्। यत्पुरुषेण हविखा देवा यज्ञमतन्वत। वसन्तोऽस्यासीदाज्यं ग्रीक्ष्म इदमः शरद्धविः। सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः। देवा यज्ञन्तन्वाना अबध्नन् पुरुषं पशुम्। जज्ञेन यज्ञमयजन्त देवा स्तानि धर्माणि प्रथमान्य सन्नतेहनाकं महिमानः। सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। हरिः ॐ। सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्पृत्वा त्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम्। उतामृतत्वशीशानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः। पादोऽस्य विश्वाभूतानि
त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुखः पादोऽस्येह भवत्पुनः ततो विघ्वं व्यक्रामः स शनान शने अभि ततो विराडजायत विराजो अधिपुरुखः स जातो अत्यरिच्य तपश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूताः संभृतं प्रखदाज्यं पशोस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहूतरिचः सामानि जगनीरे छन्दागुंसि जगनीरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दशवा अजायन्त ये के चोभयादतः गावो ह जगनीरे तस्माज्जाता अजावयः तं जज्ञं बर्हि किं प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च ये यत्पुरुखं यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रात् तथा लोकान् अकल्पयन् जत्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्ष्म इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जज्ञन्तन्वान अबध्नन् पुरुखं पशुं जज्ञेन जज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्य सन्नतेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरिः ॐ सहस्रशीरिखा पुरुखः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः त्यतिष्ठद्दशाङ्गुलं पुरुख एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुखः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुखः पादोऽस्येह भवत्पुनः ततो विघ्वं व्यक्रामः स शनान शने अभि ततो विराडजायत विराजो अधिपुरुखः स जातो अत्यरिच्य तपश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूताः संभृतं प्रखदाज्यं पशोस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च ये
तस्माद्यज्ञात् सर्वहोतारिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दशवा अजायन्त जेके चोभयादतः गावो ह जग्निरे तस्मात्तस्माज्जाता अजावयः तं जज्ञं बर्हिखिं प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च ये यत्पुरुखं यदधोः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् जत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्ष्म इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जज्ञन्तन्वान अबध्नन् पुरुखं पशुं जज्ञेन जज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्य सन्नतेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरिः ॐ सहस्रशीरिखा पुरुखः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः त्यतिष्ठद्दशाङ्गुलं पुरुख एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुखः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुखः पादोऽस्येह भवत्पुनः ततो विघ्वं व्यक्रामः शनानशने अभि ततो विराडजायत विराजो अधिपुरुखः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूताः संभृतं प्रखदाज्यम् पशोस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहूतारिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दशवा अजायन्त जेके चोभयादतः गावो ह जग्निरे तस्मात्तस्माज्जाता अजावयः तं जज्ञं बर्हिखिं प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च ये
यत्पुरुखं यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्ष्म इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यज्ञन्तन्वान अबध्नन् पुरुखं पशुं जग्नेन यज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्य सन्नतेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरिः ॐ सहस्रशीरिखा पुरुखः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्पृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुख एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशीशानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुखः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुखः पादोऽस्येह भवत्पुनः ततो विघ्वं व्यक्रामः शनानशने अभि ततो विराडजायत विराजो अधिपुरुखः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः संभृतं प्रखदाज्यम् पशोस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहूतरिचः सामानि जग्नीरे छन्दागुंसि जग्नीरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दशवा अजायन्त ये के चोभयादतः गावो ह जग्नीरे तस्माज्जाता अजावयः तं जज्ञं बर्हिखिं प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखयश्च ये यत्पुरुखं यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत
नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रात्तथा लोकान् अकल्पयन् जत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्ष्म इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवा जज्ञन्तन्वान अबध्नन् पुरुषं पशुं जज्ञेन जज्ञमयजन्त देवा स्तानि धर्माणि प्रथमान्य सन्नतेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरिः ॐ।